ॐ आरोगो भ्राजः पठरः पतङ्गः स्वर्णरो ज्योतिषीमान् विभासः ते अस्मै सर्वे दिवमातपन्ति ऊर्जन्दुहाना अनपस्फुरन्त इति कश्यपोऽष्टमः स महामेरुन्न जहाति तस्यैषा भवति यत्ते शिल्पं कश्यपरोचनावत् इन्द्रियावत्पुष्कलं चित्रभानु यस्मिन् सूर्या अर्पिता सप्तसाकं तस्मिन् राजानमधिविश्रयेममिति ते अस्मै सर्वे कश्यपा ज्योतिर्लभन्ते तान् सोमः कश्यपादधिनिर्धमति भ्रस्ता कर्मकृतिवैवं प्राणो जीवानीन्द्रियजीवानि सप्तशीर्षण्याः प्राणाः सूर्या इत्याचार्याः अपश्यमहमेतान् सप्तसूर्यानिति पञ्चकर्णो वात्स्यायनः सप्तकर्णश्च प्लाक्षिः आनुश्रविक एव नौ कश्यप इति उभौ वेदयिते न हि शेकुमिव महामेरुं गन्तुम् अपश्यमहमेतत्सूर्यमण्डलं परिवर्तमानं गार्ग्यः प्राणत्रातः गच्छन्त महामेरुम् एकञ्जाजहतं भ्राजपटरपतङ्गानिहने तिष्ठन्नातपन्ति तस्मादिह तप्त्रितपाः अमुद्रेतरे ॐ